जनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्ति मन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीन मन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततं महागणेश पञ्चरत्न मादरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात् ॐ गणेशाय नमः। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् ఓం గణేశాయ నమః। నా ఈ శ్రీ మహాగణేశ పంచరత్న స్తోత్రం కనుక మీకు నచ్చితే లైక్, షేర్, కామెంట్ మరియు సబ్స్క్రైబ్ చేస్తారని ఆశిస్తున్నానండి। ధన్యవాదాలు। థ్యాంక్ యూ ఫర్ వాచింగ్।